तटिल्लेखा तन्विं तपनशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्याटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो दधति भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रास्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्त तेन मनसा शरीरार्धं शम्भोर् अपरमपि शङ्के हृतमभूत् यदे तत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानं कुटिलशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं दधितमनुगृह्णाति च शिवा स्तवाज्ञामालम्ब्य क्षणि क्षणचलितयो भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत्पूजा पूजा, पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् करोथं समकुटाः विरिञ्चिः पञ्चत्वं प्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदोयातिनिधनं वितन्त्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति तत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्या क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशुखमखिलमात्मार्पणदृशा स्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्या जरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमुखाद्यादिविशदः कराळं यक्ष्वेळं कबलितवतः का कालकलना न शम्भोस्तन्मूलं तव किरीटं वैरिञ्चं परिहरपुरः कैटबभिदः कठोरे कोटीरे स्खलसिजहिजम्भारिमकुटं प्रणम्रेश्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितः भी निषेव्ये नित्येत्वा महामिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं श्रीमात्रे नमः